गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रज श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यता दिक्षु तावका त्वयि धृता सवस्त्वां विचिन्वते शरदुदाशये साधु जातसद् सरसिजोदरा श्रीमुषादृशा सुरतनाथ ते अशुल्कदासिका वरदनिघ्नतो नेह किं वध विषजलाप्ययात् व्यालराक्षसात् वर्षमारुताद्वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् ऋषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृक् विखनसार्थितो विश्वगुप्तये सखौ देयिवान् सात्वतां कुले विरचिता भयं वृष्णिधूर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकराग्रहं व्रजजनार्तिहन् वीरयोषितां निजजनस्मया ध्वंसनस्मिता भज सखे भवत् किङ्करीस्मनो जलरुहाननं चारुदर्शया प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु न कृन्धिरुच्चयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमुह्यते अधरसीगुणाप्याययस्वना तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ये भूरिदा जना प्रहसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशा कुहकनो मना क्षोभयन्ति चलसि यद्व्रजात् चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्कुरे सीदतीति न कलिलतां मना कान्त गच्छति दिनपरीक्षये नीलकुन्तले वनरुहाननं बिभृदावृतं घनरजस्वलं दर्शयन्मुहुर्मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेष्वर्पयादिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुस्तुचुम्बितं इतररागविस्मरणं नृणां वितरवीरनस्ते अधरामृतम् अठति यद्भवान् अह्निकाननं त्रुटियुगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदेक्षतां पक्ष्मकृदृशां पतिसुतान्वया भ्रातृबान्धवान् अतिविलङ्घ्यते अन्त्यच्युतागताः गतिविदस्तवोद्गीतमोहिताः। हितवयोषिता कस्त्यजेन्निशि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरश्रियो वीक्ष्य धामते मुहुरति स्पृहा मुह्यते मना व्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्रलं विश्वमङ्गलं त्यजमनाक्षना त्वत्स्पृहात्मना स्वजनहृदृजां यन्निषूदनम्। यत्ते सुजातचरणाम्बुरुहं स्तनेषु भीताः शनैः प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यततेन किं स्वेत् कूर्पादिभिर्भ्रमति धीर्भवदायुषां न। हरे कृष्णा हरे कृष्णा।